नमस्कारः स्वागतमत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे अहमस्मि प्रणवदेव आर्यः सम्प्रति अद्यतनवार्ताः अप्रत्यक्ष करक्षेत्रे अभिनव व्यवस्था प्रवर्तनकारी जीएसटी इति वस्तु सेवा कर विधेयकं गतवासरे कांग्रेस दलीय विरोधानन्तरमपि लोकसभया अभ्युपगतम् विधेयकस्य पक्षे 25+300 सदस्यैः विधेयकं विरुद्ध च 37 सदस्यैः मतदानानि विहितानि केन्द्रेण राज्यानि समाश्वासितानि यत् अस्याः नूतनायाः करव्यवस्थायाः प्रवर्तनानन्तरं यदि कीदृग् विधापि राजस्व क्षतिर्भवति चेत् तत्पूर्तिः विधास्यते वस्तु सेवाकर प्रणालीयम् आगामिवर्षे एप्रिल् मासस्य प्रथमदिवसात् आरप्स्यते केन्द्रप्रशासनेन महत्वाधायिनां तिस्त्रीणां सामाजिकयोजनानां क्रियान्वयनाय स्वीकृतिः प्रदत्ता अस्ति प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षे समायोजिते मन्त्रिमण्डलीय उपवेशने सर्वेषु राज्येषु अटलसेवानिवृत्तिभृतियोजनायाः प्रधानमन्त्रिसुरक्षायोजनायाः प्रधानमन्त्रिजीवनज्योतिबीमायोजना आगोपयोजनायाश्च प्रवर्तनायै स्वीकृतिः प्रदत्ता अटलसेवानिवृत्तिभृतियोजनान्तर्गतं प्रथमे वर्षे प्रायः 2 कोटिमिताः जनाः सदस्यताम् अवाप्स्यन्ति इति आकल्प्यते प्रधानमन्त्रिसुरक्षायोजनान्तर्गतं 12 रूप्यकात्मकं वार्षिकशुल्कम् आदाय 2 लक्षरूप्यकात्मकः दुर्घटनागोप विधास्यते 18-70 वर्षीयः कोऽपि जनः योजनाया अनया लाभान्वितो भवितुम् अर्हति अपरतः प्रधानमन्त्रिजीवनज्योतिबीमेति आगोपयोजनान्तर्गतं 30+300 रूप्यकात्मकं वार्षिकशुल्कं प्रदाय 2 लक्षरूप्यकात्मकं जीवनागोपसौविध्यम् अवाप्तुं शक्यते अनया योजनया 18-50 वर्षीयः कोऽपि जनः लाभान्वितो भवितुम् अर्हति एतासां तिसॄणाम् अपि सामाजिकयोजनानां घोषणा आर्थिकसङ्कल्पपत्रे विहिता आसीत् साम्प्रतम् एतासां योजनानाम् औपचारिकः समारम्भः प्रधानमन्त्रिणा नरेन्द्रमोदिना अस्य मासस्य 9 दिवसात् विधास्यते भारतेन भारत ईरान देशाभ्यां गतवासरे चाबहार नौपत्तन विकासाय सन्धिपत्रे हस्ताक्षराणि विहितानि कूटनीतिकदिशा अयं सुतरां महत्वपूर्णः पदक्षेपः वर्तते इत्थं भारताय साम्प्रतं पाकिस्तान सीमाप्रवेशं विनैव अफगानिस्तान गमनाय सामुद्रिकस्थलमार्गावाप्तिः भविष्यति ईरान यात्रा प्रसंगे तद्देशं साम्प्रतेन मार्ग परिवहन राजमार्ग मंत्रिणा नितिन गडकरी वर्येण तद्देशीय नेतृभिश्च विस्तरतो विचारणानन्तरं अत्र सन्धिपत्रे हस्ताक्षराणि विहितानि ईरान राष्ट्राध्यक्षेण हासन रूहानिना निगदितं यत् चाबहार नौपत्तनस्य विकासे भारतस्य सहयोगेन उभयोः देशयोः पारस्परिक सम्बन्धाः भूयोपि सुदृढाः भविष्यन्ति चाबहार नौपत्तनम् ईरानस्य दक्षिणपूर्वीयतटे सिस्तान बलूचिस्तान प्रान्ते विद्यते प्रधानमन्त्रिणा नरेन्द्रमोदिना चीनयात्रायाः प्राक् आश्वासितं यत् तस्य यात्रेयं नैकक्षेत्रेषु सहयोगसंवर्धनार्थम् आधारभूतं भविष्यति एशियाक्षेत्रे च स्थिरतां प्रगतिं समृद्धिं च दृढयिष्यति प्रधानमन्त्री श्रीमोदी अस्मिन् मासे 14-16 दिनाङ्कं यावत् चीनयात्रां विधास्यति बीजिङ्ग् शङ्घाई चातिरिच्य असौ चीनराष्ट्राध्यक्षस्य पैतृकस्थलं शियानं प्रत्यपि गमिष्यति प्रधानमन्त्री शङ्घाई नगरे उद्योगपतिभिः साकं सम्भाषणं विधास्यति चीनदेशानन्तरम् असौ अस्मिन् मासे 17-दिनाङ्के मङ्गोलियायात्रां विधास्यति मङ्गोलिया भारतयोः राजनीतिकसम्बन्धः 60-वर्षपुरातनः वर्तते मंगोलियादेशे साम्प्रतं लोकतंत्र रजत जयंती वर्षो प्रवर्तते यात्रायाः अन्तिमे चरणे असौ 18-दिनाङ्के दक्षिण कोरिया राजधानीं सियोल नगरं प्राप्स्यति तत्रत्य राष्ट्रपतिना साकं द्विपक्षीय संबंध विषये चर्चां विधास्यति तत्रत्य उद्योगपतयः निवेशकाश्च मेक इन इंडिया कार्यक्रमे सहयोगाय निमंत्रयिष्यन्ते शताब्दस्य अस्य द्वितीय वर्षस्य हिट एंड रन इति यान संघट्टः पलायनं चेति प्रकरण अभियुक्ताय चलचित्र निर्मात्रे सलमान खानाय 5 वर्षात्मकः कारादण्डः श्रावितोऽस्ति अत्र प्रकरणे अनैच्छिक हत्यायाः दोषी असौ 5 वर्षात्मकेन सश्रम कारादण्डेन दण्डितः परञ्च मुम्बय्याः उच्चन्यायालयेन मासस्य अष्टमदिवसं यावत् अस्मै अल्पकालिकी प्रतिभूतिः प्रदत्ता अस्ति
अतो असौ झटिति कारावासं न प्रविष्टः। मुंबय्याः सत्र न्यायालयस्य अतिरिक्त सत्र न्यायाधीशेन डी डब्ल्यू देशपांडे वर्येण प्रोक्तं यत् प्रकरणम् एतत् अनैच्छिक हत्यायाः सिद्धम्। अपि च अत्र प्रकरणे सलमान खान विरुद्ध्य प्रस्तुताः समेपि आरोपाः सिद्धाः एव। साम्प्रतम् अवर न्यायालयस्य निर्णयम् एनं विरुद्ध्य प्रस्तुतां याचिकाम् अभिलक्ष्य श्वः न्यायालये वादश्रवणं भविता। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनः समागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।